ओ नम भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः ओम श्री ह्री सरस्वत नम हरि ओ तत्सुरभ्यो नम हरिओं एंड वेलकम टू टुडे सेशन ऑफ गीता Om to all the divine Atma Jyotis. Today, let us practice shlokas 12, 13, and 14. So, you will hear Padmaji's voice and my voice repeating. You all, please uh, say it out loud on mute when my voice is heard. Let us begin. Tasya. Tasya. Sainjanayan. सञ्जनयन् हर्षं हर्षम् कुरु कुरु वृद्धः वृद्धः पितामहः पितामहः सिंह सिंह नादं नादं विनद्य विनद्य उच्चैः

पितामहः गुरुवृद्धः पितामहः सिंहनादं विनद्योचैः सिंहनादं विनद्योचैः शङ्खं दद्मौ प्रतापवान् शङ्खं दद्मौ प्रतापवान् तस्य सञ्जनयन् हर्षम् कुरुवृद्धः पितामहः तस्य सञ्जनयन् हर्षम् कुरुवृद्धः पितामहः सिंहनादं विनद्योचैः शङ्खं दद्मौ प्रतापवा सिंहनादम् विनद्योचैः शङ्खं दद्मौ प्रतापवान् तस्य संजनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादं विनद्योचैः शङ्खं दद्मौ प्रतापवान् ृद्धः पितामहः सिंहनादं शङ्खं दद्मौ प्रतापवान् द old ओल्ड् मेन् आफ् Kuru द ग्लोरियस् glorious patriarch भीष्म रोड् लैक् अ लायन् ಆಗ ಕುರುವಂಶದ ಪಿತಾಮಹ ಮಹಿಮಾನ್ವಿತ ಭೀಷ್ಮನು ಸಿಂಹದಂತೆ ಗರ್ಜಿಸಿದನು ಮತ್ತು ತನ್ನ ಶಂಖವನ್ನು ಬಹಳ ಜೋರಾಗಿ ಊದಿದನು ಇದರಿಂದ ದುರ್ಯೋಧನನಿಗೆ ಬಹಳ ಸಂತೋಷವಾಯಿತು तत ते भे चणव पणव अनक अनक गो गो मुखा मुखा सहसा सहसा एव एव अभ्यहन्यन्त अभ्यहन्यन्त सह सह शब्दः शब्दः तुमूलः तुमूलः अभवत् अभवत् तथा शङ्खाश्च भेर्यश्च

तुमुलोभवत् सशब्दस्तुमुलोभवत् ततः शङ्खाश्च भेर्यश्च पणवानकगोमुखाः ततः शङ्खाश्च भेर्यश्च प्रणवानक गोमुखाः

ಕೆಟಲ್ ಡ್ರಮ್ಲಿಂಗ್ ಅದರ ನಂತರ ಶಂಖಗಳು ನಗಾರಿ ರಣಕಹಳೆ ತುತ್ತೂರಿಗಳು ಮತ್ತು ಕೊಂಬುಗಳು ಇದ್ದಕ್ಕಿದ್ದಂತೆ ಮೊಳಗಿದವು ಮತ್ತು ಅವುಗಳು ಎಲ್ಲವೂ ಸೇರಿದ ಧ್ವನಿ ಅಗಾಧವಾಗಿತ್ತು ತೇತೈ ಶ್ವೇತೈ ಹಯೈ ಹಯೈ ಯುಕ್ತೆ ಯುಕ್ತೆ ಮಹತಿ ಮಹತಿ ಸ್ಯಂದನೆ ಸ್ಯಂದನೆ स्थितौ स्थितौ माधवह माधवह पांडवह पांडवह च च एव एव दिव्यौ दिव्यौ शंखौ शंखौ प्रदद मतुहु प्रदद मतुहु ततः श्वेतैर्हयैर्युक्ते ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदधमतुः दिव्यौ शङ्खौ प्रदध्मतुः ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रध्मतुः माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रधद्मतुः ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रधद्मतुः ततः श्वेत्यैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रधद्मतुः ಮಾಧವನ ಬ್ಲೂ ದಿವೈನ್ ನಂತರ ಪಾಂಡವ ಸೈನ್ಯದ ಮಧ್ಯದಿಂದ ಬಿಳಿ ಕುದುರೆಗಳು ಎಳೆಯುತ್ತಿದ್ದ ಅದ್ಭುತವಾದ ರಥದಲ್ಲಿ ಕುಳಿತು ಮಾಧವ ಮತ್ತು ಅರ್ಜುನರು ತಮ್ಮ ದಿವ್ಯ ಶಂಖಗಳನ್ನು ವಿಲ್ ಎಂಡ್ ಆಫ್ಟರ್ ದ ಪ್ರೇಯರ್ ಇಫ್ ಎನಿವನ್ ಹ್ಯಾಸ್ ಎನಿ ಕ್ವೆಶನ್ಸ್ ಪ್ಲೀಸ್ stay back. ಯಾರಿಗಾದ್ರು ಏನಾದರೂ ಪ್ರಶ್ನೆ ಇದ್ರೆ ಅಥವಾ ಏನಾದರೂ ಸಹಾಯ ಬೇಕಿದ್ರೆ ದಯವಿಟ್ಟು ಪ್ರಾರ್ಥನೆ ಮುಗಿದ ನಂತರ ಹೆಲ್ಪ್ ಮಾಡಬಹುದು असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय ओम शांति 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 ॐ कम करोति वाचालं

लोका समस्ता सुखिनो भवन्तु हरि हिओ श्री गुरुभ्यो नमः हरि ओम एंड थैंक यू फॉर जॉइनिंग टुडे सेशन को धन्यवाद हरि ओम थैंक यू थैंक यू पद्मा जी थैंक यू सो हरि ओम हरि ओम Thank, Thank you. you. Thank you.